श्रीपरमात्मने नमः अथदशमोऽध्यायः श्रीभगवान्वाच भूयैव महाबाहो शृणु मे परमं वच यद्येहं प्रियमानाय वक्षामि हितकाम्या न मे विदुः सुरगणा प्रभवं न महाक्षयः अमादिर्हि देवानां च सर्वशाः यो मामजमनादिं च व्यतिलोकमहेश्वरम् असम्मूढसमर्थेषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं तमः क्षमः सुखं दुःखं भवो भावो भयं चाभयमेव च अहिंसा समतातुष्टिस्तपोदानं यशो यशः भवन्त्ये भावाभूतानां मर्त एव पृथग्विदाः महर्षयः सप्तपूर्वे चत्वारो मनवास्तता मद्भावा मानसा जाता येषां लोक इमः प्रजाः एतां विभूतिं योगञ्च मम यो व्यतीतवताः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभव मत्तसर्वं प्रवर्तते इति मत्वा भजन्ति मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामोपयान्ति ते तेषामेवानुकम्पार्थम् अहं ज्ञानजं तमाह ज्ञानदीपेन भास्वता अर्जुनं वाच परं ब्रह्म धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिरेवमयं विभुम् अौस्त्वां सर्वे अशितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मान् वदशि केशव न हि ते भगवन् व्यक्तिन् विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं व्यतत् पम पुरुषोत्तमा भूत भावना भूतेशो देव देवा जगत्पदे वक्तु महर्षिशेषिना दिव्यायात्मा विभूतया याभीर विभूति भीरलोकान यमांस्तम् व्यप्तिष्ठसि कतम विद्याम् योगिस्त्वं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽषि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तेर्हि शृण्वतो नास्ति मे श्रीभगवान् उवाच हन्तति कथयिष्यामि दिव्यायात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा बुडाकेश सर्वभूताशयस्थितः अहमादिश्यमद्यं च भूतानामन्त एव च आदित्यानामहं विष्णोर्ज्योतिषाम्रवीरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्ष रक्षसां वसूनां पावकश्चास्मि मे पुरोधसं च मुख्यं मां विदे पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मि कमक्षरं यज्ञानां जपयज्ञो जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थसर्ववृक्षाणां देवर्षीणाञ्च नारदः गन्धर्वाणां चित्ररथसिद्धानां कपिलो मुनिः उच्चैः श्रवसमस्वाणां विद्धि मम ऐरावतं गजेन्द्राणां नराणां च जनराधिपम् आयुधानामां व्रजं धेनूनामस्मि कामदु प्रजनश्चास्मि कन्दर्प सर्पाणामस्मि वास्मिके हि अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमसंयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामं मृगाणाञ्च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामस्य रामशस्त्रभृतामहं झषानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मद्यं च वाहम् अर्जुन वादः प्रवदता माम् अक्षराणा मका अक्षराणां द्वन्द्वसामासिकस्य च अहमेवाक्षयकालो ताताहं विश्वतो मुखा, मृत्यो सर्वहरस्याहम् उद्भवश्च भविष्यतां कीर्तिः श्रीवाक्च नारीणां स्मृतिर्मेधा क्षमा बृहत्साम तथा साम्नां गायत्री मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः दूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनां प्यहं व्यास कवीना मोशना कविः दण्डोदमयतामस्मि नितिरश्मि जिगीषतां मौनं चैवास्मि गुह्याणां ज्ञानं ज्ञानवता मां यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप यशतुशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिर्मत्सत्त्वं श्रीमदुर्जेतमेव वा तत्तदेवावगच्छ मम तेजों सम्भवम् अथवा बहुनैतेन नैतेन किं ज्ञातेन तव अर्जुन विष्ठव्याहमिदं कृष्णम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु